આપ સૌને મારા જય શ્રી કૃષ્ણ યુટ્યુબ ચેનલ વ્રત કથાઓ આપનું સ્વાગત છે આજે આપણે આ વિડીયોમાં શિવજીના એકસો આઠ નામનો જાપ કરીશું મહાકાલેશ્વરમ રૂદ્રમ જ્યોતિર્લિંગ નમાહમ મૃત્યુયમ મહાદેવમ शङ्करं सुखदायकम् ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कर्पदिने नमः ॐ नीललोहिताय नमः ॐ शंकराय नमः ॐ शूलपाणिने नमः ॐ ख नमः ॐ विष्णुवल्लभाय नमः ॐ शिपिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ कण्यठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ क्षतिकर्णाय नमः शिवाप्रियाय नम ओ उग्रा नम नमः, नम ओं कमार अंधकारशूर शुद्धाय नम ओ गंगाधराय नम ओं ललाटाक्षाय नम ओ कलिकलाय नम कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जटाधराय नमः ॐ कैलाशवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषागाय नमः ॐ वृषभारुठाय नमः ॐ भस्मोद्रिलिप्तविग्रहाय नमः ॐ श्यामप्रियाय नमः ॐ स्वरमयाय नमः ॐ त्रयीमृते नमः ॐ अनिश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्गशाय नमः ॐ गिरिशाय नमः ॐ अन्धाय नमः ॐ भृगुभृषणाय नमः ॐ भृगाय नमः ॐ गिरिधन्वे नमः ॐ गिरिप्रियाय नमः ॐ कृतिवाससे नमः ॐ पुराराते नमः ॐ भगवते नमः ॐ प्रमथाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतन्वे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरुवे नमः ॐ व्योमकेशाय नमः ॐ महाशेन जनकाय नमः ॐ चारुविक्रमाय नमः रुद्राय नमः ॐ भूतपते नमः ॐ स्थाणवे नमः ॐ अहिबुद्ध्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ओम खंड्य पर्शवे नम ओम रजसे नम ओं नमः नम मृडाय नम ओम पशुपते नम ओम देवाय नम ओम महादेवाय नम ओम अव्याय नम ओम हरे नमः ओम पगनेत्रविदे नमः ओम अव्यक्ताय नमः ओम दक्षाद्वहराय नमः ओम हराय नमः ओम पुषांद भीदे नमः ओम अव्यग्राय नमः ओम शहस्त्रक्षाय नमः ओम शहस्त्रपदे नमः अपवग्रप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः ॐ त्रिलोचनाय नमः इति श्रीवाष्टोन्तर्शतनामावली समाप्ता ॐ नमः शिवाय વ્રતકથાઓ તરફથી આપ સૌને પવિત્ર શ્રાવણ માસની શુભકામનાઓ પવિત્ર શ્રાવણ માસમાં ભગવાન શિવની આરાધના માટેના વિવિધ વિડીયો તેમજ શ્રાવણ માસમાં આવનાર બધા જ વ્રતોની વિધિ વાર્તા આરતી થાળ વગેરે અમારી ચેનલ વ્રત કથાઓ પર ગુજરાતી ભાષામાં ઉપલબ્ધ રહેશે આવા ભક્તિભર્યા વિડીયો માટે અમારી ચેનલ વ્રત કથાઓને સબસ્ક્રાઈબ કરો અને બે પ્રેસ કરો જેથી અમારા વિડીયોની જાણકારી તમને મળતી રહે હર હર મહાદેવ હર